ನಮಸ್ಕಾರ, ಶುಭೋದಯ ಸ್ನೇಹಿತರೆ. ನನ್ನೆಲ್ಲ ಆಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಗುರುವಾರ. ಈ ದಿನ ವಿಶೇಷವಾಗಿ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ಸ್ಮರಣೆಯನ್ನು ಮಾಡೋಣ. ಜೀವನದಲ್ಲಿ ಏನೇ ಒಂದು ಅಡೆತಡೆಗಳು ಆಗ್ತಾ ಇದೆ ನಮಗೆ ಅಂದರೆ ಖಂಡಿತವಾಗ್ಲೂ ಅಲ್ಲಿ ನಾಗನ ದೋಷ ಇದ್ದರೂ ಕೂಡ ಅಡೆತಡೆಗಳಾಗ್ತಾ ಇರುತ್ತೆ. ಆ ದೋಷಗಳೇನೇ ಇದ್ದರೂ ಪರಿಹಾರ ಮಾಡು ಅಂತ ಹೇಳಿ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ಮೊರೆಯನ್ನು ಹೋಗಬೇಕು ಮನುಷ್ಯರು. ಹಾಗಾಗಿ ಈ ದಿನ ವಿಶೇಷವಾಗಿ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ಶ್ಲೋಕ ಪಾರಣ ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಷೋಡಶ ನಾಮವನ್ನು ನಾನು ನಿಮಗೆ ಪಾರಣ ಮಾಡಿ ಕೇಳಿಸ್ತಾ ಇದ್ದೀನಿ. ಮೊದಲನೇದಾಗಿ ಒಂದು ಸಂಕಲ್ಪವನ್ನು ಹೇಳ್ಬಿಡ್ತೀನಿ. ಈ ಸಂಕಲ್ಪವನ್ನು ನೀವು ಕೇಳಿಸ್ಕೊಂಡು ನಮಸ್ಕಾರ ಮಾಡ್ಕೊಳ್ಳಿ. ತದನಂತರ ನೀವು ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ಅಸ್ಯ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಷೋಡಶನಾಮ ಸ್ತೋತ್ರ ಮಹಾಮಂತ್ರಸ್ಯ ಅಗಸ್ತ್ಯೋ ಭಗವಾನ್ ಋಷಿಃ ಅನುಷ್ಟುಪ್ ಛಂದಃ ಸುಬ್ರಹ್ಮಣ್ಯೋ ದೇವತಾ ಮಮೇಷ್ಟ ಸಿದ್ಧ್ಯರ್ಥೇ ಜಪೇ ವಿನಿಯೋಗಃ. ಈಗ ನಮಸ್ಕಾರ ಮಾಡಿಕೊಂಡು ಶ್ಲೋಕವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳಿ ಸ್ನೇಹಿತರೆ. ಷಡ್ವಕ್ತ್ರಂ ಶಿಖಿವಾಹನಂ ತ್ರಿನಯनं ಚಿತ್ರಾಂಬರಾಲಂಕೃತಾಂ ಶಕ್ತಿಂ ವಜ್ರಮಸಿಂ ತ್ರಿಶೂಲಮಭಯಂ ಕೇಟಂ ಧನುಶ್ಚಕ್ರಕಂ ಪಾಶಂ ಕುಕ್ಕುಟಮಂಕುಶಂ ಚ ವರದಂ ಹಸ್ತೈರ್ದಧಾनं ಸದಾ ಧ್ಯಾಯೇದೀಪ್ಸಿತಸಿದ್ಧಿದಂ ಶಿವಸುतं ಸ್ಕಂದಂ ಸುರಾರಾಧಿತಂ. ಪ್ರಥಮೋ ಜ್ಞಾನಶಕ್ತ್ಯಾತ್ಮಾ ದ್ವಿತೀಯಃ ಸ್ಕಂದ ಏವ ಚ ಅಗ್ನಿಗರ್ಭಸ್ತುತೀಯಸ್ತು ಬಾಹುಲೇಯಶ್ಚತುರ್ಥಕಃ ಗಾಂಗೇಯಃ ಪಂಚಮಂ ಪ್ರೋಕ್ತ ಷಷ್ಠಃ ಶರವಣೋದ್ಭವಃ ಸಪ್ತಮಃ ಕಾರ್ತಿಕೇಯಶ್ಚ ಕುಮಾರಶ್ಚಾಷ್ಟಮಸ್ತಥಾ ನವಮಃ ಷಣ್ಮುಖಃ ಪ್ರೋಕ್ತ ತಾರಕಾರಿ ಸ್ಮೃತೋ ದಶ ಏಕಾದಶಶ್ಚ ಸೇನಾನೀ ಗುಹೋ ದ್ವಾದಶ ಏವ ಚ ತ್ರಯೋದಶೋ ಬ್ರಹ್ಮಚಾರಿ ಶಿವತೇಜಶ್ಚತುರ್ದಶಃ ಕ್ರೌಂಚದಾರಿ ಪಂಚದಶಃ ಷೋಡಶಃ ಶಿಖಿವಾಹನಃ. ಷಡ್ವಕ್ತ್ರಂ ಶಿಖಿವಾಹನಂ ತ್ರಿನಯनं ಚಿತ್ರಾಂಬರಾಲಂಕೃತಾಂ ಶಕ್ತಿಂ ವಜ್ರಮಸಿಂ ತ್ರಿಶೂಲಮಭಯಂ ಕೇಟಂ ಧನುಶ್ಚಕ್ರಕಂ ಪಾಶಂ ಕುಕ್ಕುಟಮಂಕುಶಂ ಚ ವರದಂ ಹಸ್ತೈರ್ದಧಾनं ಸದಾ ಧ್ಯಾಯೇದೀಪ್ಸಿತಸಿದ್ಧಿದಂ ಶಿವಸುतं ಸ್ಕಂದಂ ಸುರಾರಾಧಿತಂ. ಪ್ರಥಮೋ ಜ್ಞಾನಶಕ್ತ್ಯಾತ್ಮಾ ದ್ವಿತೀಯಃ ಸ್ಕಂದ ಏವ ಚ ಅಗ್ನಿಗರ್ಭಸ್ತುತೀಯಸ್ತು ಬಾಹುಲೇಯಶ್ಚತುರ್ಥಕಃ ಗಾಂಗೇಯಃ ಪಂಚಮಂ ಪ್ರೋಕ್ತ ಷಷ್ಠಃ ಶರವಣೋದ್ಭವಃ ಸಪ್ತಮಃ ಕಾರ್ತಿಕೇಯಶ್ಚ ಕುಮಾರಶ್ಚಾಷ್ಟಮಸ್ತಥಾ ನವಮಃ ಷಣ್ಮುಖಃ ಪ್ರೋಕ್ತ ತಾರಕಾರಿ ಸ್ಮೃತೋ ದಶ ಏಕಾದಶಶ್ಚ ಸೇನಾನೀ ಗುಹೋ ದ್ವಾದಶ ಏವ ಚ ತ್ರಯೋದಶೋ ಬ್ರಹ್ಮಚಾರಿ ಶಿವತೇಜಶ್ಚತುರ್ದಶಃ ಕ್ರೌಂಚದಾರಿ ಪಂಚದಶಃ ಷೋಡಶಃ ಶಿಖಿವಾಹನಃ. ಷಡ್ವಕ್ತ್ರಂ ಶಿಖಿವಾಹನಂ ತ್ರಿನಯनं ಚಿತ್ರಾಂಬರಾಲಂಕೃತಾಂ ಶಕ್ತಿಂ ವಜ್ರಮಸಿಂ ತ್ರಿಶೂಲಮಭಯಂ ಕೇಟಂ ಧನುಶ್ಚಕ್ರಕಂ ಪಾಶಂ ಕುಕ್ಕುಟಮಂಕುಶಂ ಚ ವರದಂ ಹಸ್ತೈರ್ದಧಾनं ಸದಾ ಧ್ಯಾಯೇದೀಪ್ಸಿತಸಿದ್ಧಿದಂ ಶಿವಸುतं ಸ್ಕಂದಂ ಸುರಾರಾಧಿತಂ. ಪ್ರಥಮೋ ಜ್ಞಾನಶಕ್ತ್ಯಾತ್ಮಾ ದ್ವಿತೀಯಃ ಸ್ಕಂದ ಏವ ಚ ಅಗ್ನಿಗರ್ಭಸ್ತುತೀಯಸ್ತು ಬಾಹುಲೇಯಶ್ಚತುರ್ಥಕಃ ಗಾಂಗೇಯಃ ಪಂಚಮಂ ಪ್ರೋಕ್ತ ಷಷ್ಠಃ ಶರವಣೋದ್ಭವಃ ಸಪ್ತಮಃ ಕಾರ್ತಿಕೇಯಶ್ಚ ಕುಮಾರಶ್ಚಾಷ್ಟಮಸ್ತಥಾ ನವಮಃ ಷಣ್ಮುಖಃ ಪ್ರೋಕ್ತ ತಾರಕಾರಿ ಸ್ಮೃತೋ ದಶ ಏಕಾದಶಶ್ಚ ಸೇನಾನೀ ಗುಹೋ ದ್ವಾದಶ ಏವ ಚ ತ್ರಯೋದಶೋ ಬ್ರಹ್ಮಚಾರಿ ಶಿವತೇಜಶ್ಚತುರ್ದಶಃ ಕ್ರೌಂಚದಾರಿ ಪಂಚದಶಃ ಷೋಡಶಃ ಶಿಖಿವಾಹನಃ. षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं। पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा। ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च। अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः। गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः। सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा। नवमः षण्मुखः प्रोक्त तारकारि स्मृतो दश। एकादशश्च सेनानीः गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः। क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां। शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं। पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा। ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च। अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः। गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः। सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा। नवमः षण्मुखः प्रोक्त तारकारि स्मृतो दश। एकादशश्च सेनानीः गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः। क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां। शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं। पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा। ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च। अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः। गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः। सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा। नवमः षण्मुखः प्रोक्त तारकारि स्मृतो दश। एकादशश्च सेनानीः गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः। क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां। शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं। पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा। ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च। अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः। गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः। सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा। नवमः षण्मुखः प्रोक्त तारकारि स्मृतो दश। एकादशश्च सेनानीः गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः। क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं। चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं। चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानीः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतां शक्तिं वज्रमसिं त्रिशूलमभयं केटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तुतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमं प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानी गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः।